लम्बोदरं परमसुन्दरमेकदन्तं रक्तं परं नयनं परमं पवित्रम् उद्य दिवाकर निभोज्वल विघ्नेश्वरं सकलं नमामि देया सदा सतिमण्डलमध्यवर्ती नारायणा ना सरसि च सरसन्निवेष्ट किनि और वान्मकर कुंद दवान किनिति हारी हिरनमय वापोदृत संभ चक्रा सांताकारं वजबसेनं पाद्वनावं सुरेशं दिश्वादारं बगंसद्रिशं लक्ष्मीकान्तं कमलनयनं का योगिवीर्यानगम्यं वन्दे विष्णुं महाबयारं सर्वलोकैकनाथं वन्दे देवा सुरगुरुं वन्दे जगतकारणं वन्दे पन्नगभूषणं जगदरं वन्दे पशूनापतिम् वन्दे सूर्यशशाङ्कवन्निनयनं वन्दे मुकुन्दप्रियमं वन्दे जगजनाश्रयं च वरदं वन्दे शिवं शङ्करं नमो देव्यै महादेव्यै शिवायै सततं नमः प्रकृतभद्राय नियता प्रणता स्मता मृषति निन्दितसारदिन्दो यत्रैकतो विलसितामसिताङ्गशोभाम् वृन्दावनेपि कृतया मुनगाङ्गसङ्गं राधा मुकुन्दयुगलां तदं नमामि इमानि पुष्पाणि मनोहराणि सुरासुराणामपि दुर्लभानि कल्पाद्रुमादि द्रुमजानितानि तानि पुष्पाञ्जलिर्मेषु सुखाय नित्यम्